नमो नमः सर्वेभ्यः श्रोतृजनेभ्यः। अथ इदानीं समापन्नः संस्कृत साप्ताहिकीति कार्यक्रमस्य प्रसारणकालः। तर्हि संस्कृत जगतः नानाविधान् देशविदेशस्थान् बोधगम्यान् मनोविनोदकरान् घटनाक्रमान् समाहृत्य भवतां सुखाय समुपस्थिता अहं कार्यक्रम प्रस्तोत्री लता। अभिनन्दनं प्रस्तौमि श्रोतृवृन्दान्। मान्याः श्रोतारः, जानन्ति एव भवन्तः यत् सम्प्रति समग्रमपि विश्वं वर्तते संकटापन्नं कोरोना नाम्न्याः महामार्याः आतंकेन। कोविड-19 महामारीं विरुध्य अस्माकं राष्ट्रं एकीभूय युध्यति। भवन्तोऽपि अस्माभिः सार्धं सरल सुरक्षोपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, नियमितान्तराले हस्तौ प्रक्षालयन्तु। मान्याः, अस्मदीये वेदोक्तधर्मे संस्काराणां महद्वैशिष्ट्यं महती परम्परा च विद्यते। जन्मनः प्रागेव मानवस्य संस्काराः समारभन्ते। इमे वेद प्रतिपादिताः संस्कारा एव मनुर्भवाख्यं जीवनदर्शनं समुपवर्णयन्ति। जीवनदर्शनं हि एतद् वैदिक धर्ममूलत्वेन अभिज्ञायते। धर्मोक्तानां मूल्यानाम् आचाराभावे मानवः पशुवत् भवति। श्रोतारः, अद्यतनं सुभाषितमपि एनमेव विचारं दीपयति। मधुरध्वनि लयताल संवलितं सुभाषितं गायति दिव्यानंद झाः। छिन्नमूले त्वधिष्ठाने सर्वेषां जीवनं हतम्, कथं हि शाखास्तिष्ठेयुः छिन्नमूले वनस्पतौ। यदि मूल आधार नष्ट हो जाए तो उसके आश्रय से जीवन निर्वाह करने वाले सभी का जीवन नष्ट हो जाता है। यदि वृक्ष की जड़ काट दी जाए तो उसकी शाखाएं कैसे रह सकती हैं? मूलहीनाः यथा न स्याम, अस्माभिः संस्कारगत आचार एव समाश्रयणीयः। मित्राणि, इदानीम् अग्रे सरामः प्रसंग प्रभागं प्रति। मम सहयोगी नरेन्द्र दत्त सेमवालः सुमधुरं प्रस्तौति अद्यतनं प्रसंगम्। भगवति तव तीरे नीरमात्राशनोऽहम्, विगत विषय कृष्णः कृष्णमाराधयामि। सकल कलुष भंगे स्वर्ग सोपान संगे, तरल तर तरंगे देवी गंगे प्रसीद। भगवती भवलीला मौली माले तवाम्भ, कणमणु परिमाणम् प्राणिनो ये स्पृशन्ति। अमर नगर नारी चामर ग्राहिणीनां, विगत कलि कलंका टंकमंके लुठन्ति। विगत कलि कलंका टंकमंके लुठन्ति। सम्मान्याः श्रोतारः, साप्ताहिक्यो वार्ताः हि अस्ति अग्रिमः प्रभागः। अत्र प्रभागे आसप्ताहं प्रसार्यमाणाः देश-विदेशस्तरीयाः वार्ताः प्रस्तूयन्ते। संकलनकर्ता प्रस्तोता चास्ति मम सहयोगी पुरुषोत्तम शर्मा। प्रधानमन्त्रिणा नरेन्द्रमोदिना वैश्विक नवीकरणीयोर्जसः निवेशकानाम् उपवेशनं सम्बोधितम्। प्रोक्तं च यत् सारल्येन व्यवसाय प्रवर्तनम् अस्माकं प्रमुखोद्देश्यं विद्यते। प्रधानमन्त्री नरेन्द्रमोदी राज्यानां मुख्यमन्त्रिभिः साकं कोविड संक्रमणं निराकर्तुं चर्चाम् अकरोत्। अत्रावसरे संक्रमणमपाकर्तुं सूच्यौषध विषये चर्चा अभवत्। सामाजिक दूरता परिपालन विषये च अवधानं दातव्यमिति विचारितम्। कृषिमन्त्री नरेन्द्रसिंह तोमरः प्रावोचत् यत् प्रशासनं कृषकैः साकं चर्चायै सन्नद्धमस्ति। कृषकाणां समस्यापाकर्तुं प्रशासनं सर्वसम्भवोपायान् विधास्यति। राष्ट्रिय सुरक्षा परामर्शदः अजीत डोभालः त्रिपक्षीयोपवेशने कोलंबो नगरे सहभागम् अकरोत्। द्विदिवसीयोपवेशने अस्मिन् श्रीलंका मालदीवयोः सुरक्षाधिकारिणश्च उपस्थिताः अवर्तन्त। भारतेन कोविड संक्रमणस्य निराकरणे अनारतं साफल्यम् अवाप्यते।
अपि च भारतीय क्रिकेट दलम् 8 मासानन्तरम् अन्ताराष्ट्रिय क्रिकेट स्पर्धायां स्पर्धते। साप्ताहिक्यो वार्ताभ्यः पश्चात् वयं ज्ञान विज्ञान निदर्शनानुबन्धे अत्र सोत्साहेन प्रस्तुमः साक्षात्कार विशिष्ट। भवन्तस्तु जानन्त्येव यदस्मिन् क्रमे विविध विषय सिद्धहस्तैः सह साक्षात्कारः समाचर्यते। अस्मिन् क्रमे अद्य अस्मान् निज ज्ञान प्रकर्षबलेन उपकरोति डॉक्टर तुलसीदास परोहा वर्यः। भवता सह संवादं साधयति संस्कृत पत्रकारेषु अन्यतमः सुनील जोशी। शास्त्र कलानिधि विरुदेन सम्मानिताः 15 वर्षेभ्यः छात्राणां बुद्धिवैभवस्य विस्तारकाः डॉक्टर तुलसीदास परोहा वर्याः आकाशवाण्या सह अद्य विशिष्ट संवादाय सन्ति संयुक्ताः। आचार्याय नमः, सुस्वागतम्। नमो नमः। डॉक्टर तुलसीदास परोहा वर्य संस्कृत भाषां प्रति जनानां रुचि संवर्धने स्तोत्र साहित्यस्य कीदृशं योगदानं पश्यति भवान्? उदाहृतिरूपेण प्रतिपाद्यतां कृपया। संस्कृत भाषां प्रति जनानां रुचिवर्धनाय नैकेषु उपायेषु स्तोत्र साहित्य पाठोऽपि अन्यतमः वर्तते। प्रायशः प्रतिगृहं प्रातः सायं च देवपूजने नीराजने च स्तोत्रपाठं स्तुतिं वा जनाः कुर्वन्ति। माता यदा देवपूजनं कुर्वन्ति स्तुतिं वदति तदा तस्य बालकः बालिका वा तां श्रुत्वा तेऽपि पठन्ति गायन्ति च। संस्कृतं प्रति बालानां तेन आकर्षणं जायते। संस्कृतशिक्षायाः बालानां मनसि प्रथमः संस्कारः स्तुतिपाठव्याजेन जायते। अतः संस्कृतं प्रति जनानां रुचे उत्पादनाय स्तोत्रसाहित्यस्य विशिष्टं योगदानम् अहं पश्यामि। मान्य, भवता नैकानि शास्त्राणि आत्मसात् कृतानि, पाठितानि च सन्ति। तर्हि जिज्ञासामिमां शमयतु यत् संस्कृतभाषां विज्ञाय जनः कश्चित् दर्शनप्रौढः, अन्तर्मुखी, ज्ञानोर्ध्वमुखी च कथं जायते? कास्ति चमत्कृतिः भाषायाम् अस्याम्? संस्कृताध्ययनस्य विशिष्टं फलमिदं जायते यद् अधीत संस्कृतविद्यः जनः शनैः अन्तर्मुखी जायते। सः भारतीयदर्शनशास्त्रेषु प्रोक्ताम् आत्मविद्यां ब्रह्मविद्यां च विज्ञाय परमां शान्तिम् अमन्दानन्दावस्थां च प्राप्तुं शक्नोति, यत् अन्यत्र सुलभम् एव नास्ति। साम्प्रतं यत् समाजे मनोरोगाः, अशान्तिः, द्वेषादयः अजायन्त, तस्य निदानम् औषधभक्षणेन न सम्भवति। प्रत्युत तस्य निदानम् अध्यात्मविद्यायाम् एव वर्तते, या अध्यात्मविद्या संस्कृताध्ययनेनैव लभ्यते। अतः विश्वशान्तिकामनया सर्वैः संस्कृतविद्यायाः अध्ययनम् अवश्यं कर्तव्यम् इति मे मनीषा। डॉक्टर परोहा महाभाग, संस्कृत वाङ्मये सन्ति के विज्ञान सम्मताः ग्रन्थाः ये यूनाम् आधुनिक विद्यायां साहाय्यकराः भवितुम् अर्हन्ति। वस्तुतः संस्कृतं ज्ञानविज्ञानयोः व्याख्यात्री भाषा वर्तते। विश्वस्य प्राचीनतमं साहित्यं ऋग्वेदः संस्कृते एव वर्तते। साम्प्रतं विज्ञानस्य यः विस्तारः दृश्यते, नवीनाः अनुसन्धानजन्याः उपलब्धयः वर्तन्ते, वस्तुतः एतासां मूलं वेदाः एव। अहं मन्ये अद्यावधि ज्ञातविज्ञानं पूर्वतः एव सूत्ररूपेण वेदेषु सन्निहितं वर्तते। श्रीमद्भागवते तृतीयस्कन्धे सृष्टिप्रक्रियायाः अद्भुतं वैज्ञानिकं वर्णनं लभ्यते। चिकित्सा, शल्यविज्ञानं, वृक्षायुर्वेदः, गणितं, शून्यस्य आविष्कारः, तस्योपयोगविधिश्च, त्रिकोणमितिः, वास्तुविज्ञानं, धातुविज्ञानं, शरीररचनाविज्ञानं, खगोलविज्ञानं, भूगोलशास्त्रं, रसायनविज्ञानं, भौतिकादिविज्ञानानि संस्कृतग्रन्थेषु सूक्ष्मतया वर्णितानि वर्तन्ते। मन्मते विज्ञानसम्मताः ग्रन्थाः ये हि आधुनिकविद्यायाः साहाय्यकराः भवितुं शक्नुवन्ति ते सन्ति 4 वेदाः, बौधायनस्य सुलभसूत्रं, चरकसंहिता, सुश्रुतसंहिता, वैशेषिकन्यायदर्शनं,
योगदर्शनम्, अग्निपुराणम्, श्रीमद्भागवतम् इत्यादयो ग्रन्थाः। महोदय, भवतो दिव्या वाणी काव्य कथन मंजुला साहित्य विस्तारिणी सहृदय हृदयहारिणी च वर्तते। अतः अहं विनिवेदयामि, कृपया आकाशवाणी, जनवाणी, दिव्यवाणी, नित्यवाणी, ज्ञानवाणी, मनोवाणी, उत्कर्षवाणी, विमलवाणी, संस्कृतवाणी इत्यादीनां शब्दानां विन्यासैः अमन्दानन्ददायक पद्येन निमज्जयतु श्रोतृजनान्। दिव्यता धानतो दिव्यवाणी स्मृता, लोकवाणी तथा लोकसंभाषणात्, ज्ञानविज्ञान संस्कारवाणी च सा, संस्कृताकाशवाणी भुवं भ्राजताम्, संस्कृताकाशवाणी भुवं भ्राजताम्। मान्य मनीषिन्, भवता हृदय शुद्धा, मति विशुद्धा, आत्मबुद्धा वार्ता सम्पादिता आकाशवाण्या सह बहुमूल्य समय प्रदानाय भवते धन्यवचांसि व्याहरामि मुहुर्मुहुः। नमो नमस्ते। अहं भवते अनेकान् धन्यवादान् वितरामि। धन्यवादः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे, चलो एक इरादा करते हैं, चलो खुद से वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। श्रोतारः, अधिविश्वं संस्कृतक्षेत्रे विधीयमानाः विशिष्ट गतिविधिख्यापकाः प्रबन्धाश्चापि अत्र प्रस्तूयन्ते। तर्हि संस्कृत दिग्दर्शन क्रमाख्ये अस्मिन् चरणे मम सहयोगिना नरेन्द्र दत्त सेमवालेन श्रूयन्तां संस्कृत जगतो विशिष्टाः वार्ताः। संस्कृत पत्रकारिता योगायुर्वेद वास्तुशास्त्रादीनां संरक्षिकया संवर्धिकया स्वस्तिवाचनम् इत्यनया सार्वभौमिकया संस्थया स्वकीयः दशाब्द महोत्सवः अन्तर्जालीय माध्यमेन अनुष्ठितः मंगलवासरे। मुख्यातिथित्वेन केन्द्रीय राज्यमन्त्रिणा षडङ्गीवर्येण स्वस्तिवाचनं संस्थायाः कार्येतिह्यं मुक्तकण्ठेन प्रशंसितम्। केन्द्रीय शिक्षामन्त्रिणा डॉ रमेश पोखरियाल निशंकेन च स्वकीये सन्देशे स्वस्तिवाचनं संस्थायाः कृता श्लाघा। दशाब्द महोत्सवे होरात्रयं यावत् अष्टवैदेशिकानां वक्तृणां व्याख्यानेन संस्कृतस्य वैश्विकं महत्त्वं प्रतिष्ठितम्। मध्यप्रदेशस्य उज्जयिन्यां 25 दिनाङ्कात् 27 दिनाङ्कं यावत् समायोजिते अखिल भारतीय कालिदास समारोहे त्रिदिवसीयं सारस्वत सांस्कृतिकायोजनं सुसम्पन्नम्। मध्यप्रदेश शासनस्य संस्कृति विभागस्य उज्जयिन्याः विक्रम विश्वविद्यालयस्य कालिदास संस्कृत अकादम्याः च संयुक्त तत्त्वावधाने अखिल भारतीय कालिदास समारोहः आयोजितः। गत बुधवासरे न्यूजीलैंड देशे भारतीय मूलस्य नवनिर्वाचितः संसत् सदस्यः डॉ गौरव शर्मा संस्कृत भाषायां शपथग्रहणम् अकरोत्। मित्राणि, अद्यतन बालमनो वल्लरी प्रभागे उत्तर मध्यमा कक्षीय छात्रेण धीरज सुयालः इत्यमुना गीतं बालगीतमेकं भवतां मनोमोदाय सम्प्रस्तूयते। छात्रोऽयं टिहरी गढ़वालस्य 100 वर्ष पुरातने श्री राघवाचार्य महाराज द्वारा स्थापिते मुनिकीरेति श्री दर्शन महाविद्यालये अध्ययनलग्नो वर्तते। गीतस्य रचनाकारः साहित्याकादेमी पुरस्कार भाजनीभूतः युवराज भट्टराई कविवरः।
यात्रिवृन्दाः इदानीं ऐक्यभावद्योतकम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागविशिष्टं कर्णगोचरीकर्तुम् अग्रे चलामः। अद्य संस्कृत हिन्दी कश्मीरी त्रिषु भाषासु पञ्चवाक्यानि शिक्षयति मम सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति भारतं जगतः दीर्घतमं गणतन्त्रम् अस्ति। पहला वाक्य है भारत विश्व का विशालतम गणतंत्र है। कश्मीरी में भारत छु दुनिहुक सारैखोत बुड़ जमूरियत मुल्क। द्वितीयं वाक्यमस्ति भारतीय गणतन्त्रस्य मूलं संविधानं वर्तते। दूसरा वाक्य है भारतीय गणतंत्र का मूल संविधान है। कश्मीरी में भारतस्छु पनुन जमूरी आईन। तृतीयं वाक्यमस्ति भारतीय संविधानस्य रचना 1949 वर्षे नवंबर मासस्य 26 दिनांके अभवत्। तीसरा वाक्य है भारतीय संविधान की रचना 26 नवंबर 1949 को हुई। कश्मीरी में भारतुक जमूरी आईन छु शतहु नवंबर कुंशहत कुंवहंजक दोह तैयार गोमुत। चतुर्थं वाक्यमस्ति नवंबर मासस्य 26 दिने संविधान दिवसः आचर्यते। चौथा वाक्य है 26 नवंबर को संविधान दिवस होता है। कश्मीरी में शतहु नवंबर छु जमूरी आयनुक दोह। पंचमं वाक्यमस्ति संविधानस्य प्रवर्तनं 1950 वर्षे जनवरी मासस्य 26 तिथौ अभवत्। पांचवा वाक्य है संविधान 1950 में 26 जनवरी के दिन लागू हुआ। कश्मीरी में जमूरी आईन छु कुंशहत पंसह शतहु जनवरी दोह तय लागू गोमुत। संस्कृत समुपासकाः साम्प्रतं प्रस्तूयते आन्वीक्षिकी प्रभागः। यथा भवन्तः जानन्ति अत्र क्रमे प्रवर्तमान सप्ताहे घटिताः अविस्मरणीयाः इतिहासगताः वृत्तान्ताः सविशेषं स्मर्यन्ते तावत् श्रूयन्ताम्। नवम्बर 22 तिथौ वीरांगनायाः झलकारी बाई इत्येतस्याः जन्मदिवसः परिपाल्यते। नवम्बर 24 दिनांके सिक्ख धर्मावलम्बिनः गुरु तेग बहादुरस्य बलिदान दिवसः आमान्यते। नवम्बर मासस्य 27 तिथौ प्रसिद्धस्य समाज सुधारकस्य लक्ष्मीबाई केलकर वर्यायाः पुण्यतिथिः मान्यते। अपि च नवम्बर मासस्य 28 दिनांके महद्विचारक समाज सेवी क्रान्तिकारिण्यश्च ज्योतिबा फुले वर्यायाः पुण्यतिथिः परिपाल्यते। सहृदयाः श्रोतारः साम्प्रतं सम्प्राप्ता भवदीय प्रतिक्रिया सम्प्रेषण संघोषण वेला। भवन्तः सततं नैकान् सन्देशान् सम्प्रेषयन्ति। सन्देशमाध्यमेनैव वयमत्र भवद्भिः सह भवामः प्रेरिताः। तर्हि संस्कृत साप्ताहिकी विषयिणीः स्वीय भावनाः सम्प्रेषयितुं ईमेल सङ्केतोऽस्ति संस्कृत साप्ताहिकी sanskrit@saaptaahike@gmail.com। प्रिय श्रोतारः अनेनैव सह अधुना अस्य अंकस्य समापनवेलास्ति समापन्ना। इदानीम् अत्रैवावसानं संघोषयामः। अभिनवाङ्कैः सह अग्रिमे सप्ताहे पुनरागमिष्यामः। भूयात् तावत् शुभं मङ्गलम्।